इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीत त्रिपाठी। आदौ मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अवोचत् यत् अस्माकं तृतीये कार्यकाले भारतं विश्वस्य तृतीया बृहत्तमा अर्थव्यवस्था स्यादिति सर्वकारस्य लक्ष्यमस्ति। प्रधानमन्त्री नरेन्द्र मोदी रूसस्य राष्ट्रपतिः व्लादिमीर पुतिनः च मॉस्को नगरे द्वयोः देशयोर्मध्ये जायमानस्य 22तमस्य वार्षिक शिखर सम्मेलनस्य सह अध्यक्षतां करिष्यतः। बिहारे विगतासु 24 होरासु कतिपयेषु भागेषु अत्यधिक वृष्टिः अभवत्। भारत ऋतु विज्ञान विभागेन उक्तम् आगामि 24 दिवसेषु मध्य पूर्वोत्तर पूर्वी भारतस्य केषुचित् भागेषु अत्यधिक वृष्ट्याः पूर्वानुमानम् अस्ति। भारतीय ओलम्पिक संघः इत्यनेन 22,2000 तमाब्दायाः ओलम्पिक क्रीडायाः कांस्य पदक प्राप्तः लक्ष्यभेदकः गगन नारंगः पेरिस नगरे भविष्यमाणासु ओलम्पिक क्रीडासु प्रतिस्पर्धायै भारतीय दलस्य सेफ डी मिशन इत्यनेन रूपेण नामाङ्कितः। अपि च अद्य चेन्नई नगरस्य एमए चिदम्बरम क्रीडाङ्गणे 20-20 क्रिकेट प्रतिस्पर्धायां तृतीये अन्तिमे च द्वन्द्वे भारतीय महिला क्रिकेट दलं दक्षिणाफ्रिका दलेन सह स्पर्धां करिष्यति। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अवोचत् यत् अस्माकं तृतीये कार्यकाले भारतं विश्वस्य तृतीया बृहत्तमा अर्थव्यवस्था स्यादिति सर्वकारस्य लक्ष्यमस्ति। रूसस्य मॉस्को राजधान्यां भारतीय समुदायं सम्बोधयन् श्रीमोदी अकथयत् यत् अद्यतनं भारतं यत् किमपि लक्ष्यं चिनोति तत् प्राप्नोति। सः प्रोक्तवान् यत् नूतन सर्वकारस्य स्थापनायाः अनन्तरं प्रवासी भारतीयैः सह तस्य अयं प्रथमः एव संवादः अस्ति। श्रीमोदिना इदमपि प्रोक्तं यत् तेन त्रिगुणित बलगतिभ्यां कार्यनिष्पादनस्य संकल्पः कृतः अस्ति। प्रधानमन्त्री नरेन्द्र मोदी रूसस्य राष्ट्रपतिः व्लादिमीर पुतिनः च मॉस्को नगरे द्वयोः देशयोर्मध्ये जायमानस्य 22तमस्य वार्षिक शिखर सम्मेलनस्य सह अध्यक्षतां करिष्यतः। द्वावेव नेतारौ रक्षा व्यापार निवेशोर्जा चेत्यादि विषयान् समेत्य द्विपक्षीय विषयेषु समीक्षा वार्तां विधास्यतः। तौ परस्पर हितस्य क्षेत्रीये वैश्विके विकासे चापि स्वकीयं दृष्टिकोणं स्थापयिष्यतः। ध्यानास्पदं वर्तते यत् श्रीमोदी रूसस्य 2 दिवसीयायाम् आधिकारिक यात्रायां ह्यः सायं मॉस्को नगरं प्राप्तवान्। बिहारे विगतासु 24 होरासु कतिपयेषु भागेषु अत्यधिक वृष्टिः अभवत्। ऋतुविभागेन पटना, सिवान, गोपालगंज, सारण, सहरसा, मधेपुरा, कटिहार, भागलपुर, नवादा मण्डलेषु सहैव राज्यस्य पश्चिम, दक्षिण, मध्यभागेषु अपि आगामि 24 होरासु अतिवृष्ट्याः कृते पीतवार्णिकी सञ्चेतना प्रसारिता अस्ति। भारत ऋतुविज्ञान विभागः IMD इत्यनेन आगामिषु 4 दिवसेषु मध्य पूर्वोत्तर पूर्वी भारतस्य केषुचित् भागेषु अत्यधिक वृष्ट्याः पूर्वानुमानं प्रकटितमस्ति। IMD इत्यनेन उक्तं यत् उपहिमालयीये क्षेत्रे पश्चिमबंगे, सिक्किमे, बिहारे, अरुणाचल प्रदेशे, असम राज्ये, मेघालये च एतादृशी परिस्थितिः अस्य मासस्य 12 दिनाङ्कपर्यन्तं भविष्यति। भारतीय ओलम्पिक संघः इत्यनेन 22,2000 तमाब्दायाः ओलम्पिक क्रीडायाः कांस्य पदक प्राप्तः लक्ष्यभेदकः गगन नारंगः पेरिस नगरे भविष्यमाणासु ओलम्पिक क्रीडासु प्रतिस्पर्धायै भारतीय दलस्य सेफ डी मिशन इत्यनेन रूपेण नामाङ्कितः। PV सिन्धु, अचन्ता सरथ कमलः च उद्घाटन समारोहे ध्वजवाहकत्वेन सम्मिलितौ भविष्यतः। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले
www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी अद्य रूसस्य मॉस्को नगरे अज्ञातसैनिकस्य समाधिस्थले श्रद्धाञ्जलिना सह पुष्पाञ्जलिम् अपि समर्पयत्। अवधेयं यत् अज्ञातसैनिकस्य समाधिस्थलं मॉस्को नगरस्य क्रेम्लिन् भित्तौ स्थितः एकः युद्धस्मारकः अस्ति। एतत् स्थलं तेभ्यः सोवियत् सैनिकेभ्यः समर्पितमस्ति ये द्वितीये विश्वयुद्धसमये स्वकीय प्राणाहुतिं प्रायच्छन्। दिल्ल्यारक्षिबलेन अन्ताराष्ट्रियाङ्ग प्रत्यारोपण गुल्मस्य प्रकरणे एकेन चिकित्सकेन सह 7 जनाः निगडिताः। अपराधशाखायाः आरक्षोपायुक्तः अमित गोयलः प्रोक्तवान् यत् अस्य गुल्मस्य प्रमुखः बांग्लादेशस्य एकः नागरिकः आसीत्। सः अकथयत् यत् अपराधशाखया अन्यः एकः जनः अपि निगडितः, यः रुग्णानाम् अङ्गदातॄणां च व्यवस्थापकः आसीत्। प्रत्यारोपणे सम्मिलिता एका महिला चिकित्सका अपि निगडिता वर्तते। श्रीगोयलः प्रोक्तवान् यत् आरोपिणः 19-2000 अङ्गप्रत्यारोपणस्य गुल्मं सञ्चालयन्ति। राष्ट्रपति द्रौपदी मुर्मू वर्या राष्ट्रिय विज्ञान शिक्षा अनुसंधान संस्थानं NISER इत्यस्य छात्रान् मानवतायै राष्ट्राय च स्वकीययोः शिक्षाज्ञानयोः प्रयोगं कर्तुं सम्प्रार्थितवती। भुवनेश्वरे राष्ट्रिय विज्ञान शिक्षा अनुसंधान संस्थानस्य 13तमं स्नातक समारोहं सम्बोधयन्ती सा संस्थानस्य स्नातकेभ्यः वर्धापनं प्रायच्छत्। अस्मिन् वसरे मुर्मुवर्या छात्रान् प्रेरयन्ती प्रावोचत् यत् ते स्वस्वक्षेत्रेषु सर्वश्रेष्ठकार्यं कुर्वन्तः देशाय प्रशंसां समर्जयेयुः। राष्ट्रपतिवर्या शिक्षाम् अमृततुल्यं प्रतिपादयन्ती अकथयत् यत् भारतीय भौतिकविदः CV रमणः, प्रख्यात खगोलविज्ञः गणितज्ञः पठानी समन्ता चेत्यादीनाम् अविस्मरणीय व्यक्तित्वानां निर्माणे शिक्षायाः एव योगदानं वर्तते। यद्यपि राष्ट्रपतिवर्यया विद्यार्थिनः सञ्चेतिताः सन्ति यत् ते अध्ययनानुसन्धानसमये विज्ञानप्रौद्योगिक्योः दुरुपयोगं न कुर्युः, यतः एतादृशं कार्याचरणं मानवस्य विनाशस्य कारणभूतं भवितुम् अर्हति। ध्यानास्पदं वर्तते यत् राष्ट्रपतिवर्या पुर्यां रथयात्रायाम् अन्येषु कार्यक्रमेषु च भागं भजितुं शनिवासरात् स्वकीयस्य गृहराज्यस्य ओडिशायाः 4 दिवसीयायां यात्रायां वर्तते। उत्तरप्रदेश सर्वकारेण हाथरस प्रकरणे विशिष्टान्वीक्षण दलं SIT इत्यनेन प्रस्तुतस्य प्रतिवेदनस्य अनन्तरं 6 अधिकारिणः निलम्बिताः। अद्य प्रस्तुते SIT प्रतिवेदने उक्तं यत् आयोजनस्य आयोजकानां प्रमादः एव अस्य घटनायाः मुख्य कारणम् आसीत्। SIT इत्यस्य प्रतिवेदनानुसारं हाथरस मण्डलस्य मण्डलाधिकारिणं समेत्य 6 जनाः निलम्बिताः। आकाशवाणी संवाददात्रानुसारि विशिष्टान्वीक्षण दलम् इत्यनेन प्रोक्तं यत् स्थानीय प्रशासनस्यापि अस्मिन् प्रकरणे उत्तरदायित्वं वर्तते। सदस्यद्वयोः विशिष्टान्वीक्षण दलेन उक्तं यत् षड्यन्त्रस्य आशंका तु अस्ति एव, तथापि गहनतया अन्वेषणस्य आवश्यकतापि वर्तते। प्रतिवेदने उक्तं यत् आयोजनस्य आयोजकाः जनसम्मर्दानुसारं पर्याप्त सज्जतां न कृतवन्तः। अद्य चेन्नईनगरस्य MA चिदम्बरम क्रीडाङ्गणे 20-20 क्रिकेट प्रतिस्पर्धायाः तृतीये अन्तिमे च द्वन्द्वे भारतीय महिला क्रिकेट दलं दक्षिणाफ्रिका दलेन सह स्पर्धां करिष्यति। प्रतिस्पर्धायाः अस्याः प्रसारणं सायं 7 भविष्यति। इति वार्ताः।